रागादिरोगं सततानुशक्तम् आशेषकाया प्रहृतम् अशेषम् औत्सुक्यमहारतिदं जगाना यो पूर्ववैद्याय नमोऽस्तु तस्मै अथातो दीन च ह्रिया ध्यायम् दीन च ह्रिया ध्यायम् दीनचर्याध्यायम् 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 अथातो दीनचर्याध्यायम् अथातो दीनचर्याध्यायम् अथातो दीनचर्याध्यायम् अथातो दीनचर्याध्यायम् अथातो दीनचर्याध्यायम् अथातो दीनचर्याध्यायम् व्याख्यास्यामः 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 अथातो दिनचर्याध्यायं व्याख्यास्यामः अथातो दीनचर्याध्यायं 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 व्याख्यास्यामः इति ह स्माहुर् इति ह स्माहुर् इति ह स्माहुर् इति ह स्माहुर् इति ह स्माहुः अथातो दीनचर्याध्यायं व्याख्यास्यामः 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 इति ह स्माहुरात्रेयादयो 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 इति ह स्माहुरात्रेयादयो इति ह स्माहुरात्रेयादयो अथातो दीनचर्याध्यायं व्याख्यास्यामः इति ह स्माहुरात्रेयादयो अथातो दीनचर्याध्यायं व्याख्यास्यामः
इतिहास माहुर रात्रे यादायो अतातो दिनचार्याध्यायं व्याख्यास्यामः इतिहास माहुर रात्रे यादायो अतातो दिनचार्याध्यायं व्याख्यास्यामः इतिहास माहुर रात्रे यादायो अतातो दिनचार्याध्यायं व्याख्यास्यामः इतिहास माहुरात्रे यादयो अथातो दिनचार्याध्यायं व्याख्यास्यामः इतिहास माहुरात्रे यादयो महर्षयः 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 इतिहास माहुरात्रे यादयो महर्षयः इतिहास माहुरात्रे यादयो महर्षयः इतिहास माहुरात्रे यादयो महर्षयः इतिहास माहुरात्रे यादयो महर्षयः अतातो दिनचार्याध्यायं व्याख्यास्यामः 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 इतिहास माहुरात्रे यादयोर्महर्षयः अतातो दिनचार्याध्यायं व्याख्यास्यामः इतिहास माहुः आत्रेयादयो महर्षयः अतातो दिनचार्याध्यायं व्याख्यास्यामः इतिहास माहुरात्रेयादयो महर्षयः अतातो दिनचार्याध्यायं व्याख्यास्यामः इतिहास माहुरात्रेयादयो महर्षयः ॐ श्रीगुरुभ्यो नमः हरि ओम्।